ओम श्री गणेश शारद सद्गुरु मंगलमूर्तिभ्यो नमः। अथ सामवेदीय तलवकार शाखांतर्गत छांदोग्योपनिषत् अथ शांति पाठः। आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुः श्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत्। अनिराकरणमस्तु अनिराकरणं मे अस्तु तदात्मनि निरते यः उपनिषत्सु धर्माः ते मयि सन्तु। ओम शांति शांति शांतिः। अथ प्रथमोऽध्यायः प्रथमः खण्डः उद्गीतविद्या। इति एतत् अक्षरम् उद्गीतम् उपासीत। ओम इति उद्गायते तस्य उपव्याख्यानम् येषां भूतानां पृथिवी रसः पृथिव्याः आपो रसः अपाम् ओषधयो रसः ओषधीनां पुरुषो रसः पुरुषस्य वाक् रसः वाचः ऋक् रसः रुचः सामरसः साम्नः उद्गीतो रसः सह एष रसानागं रसतमः परमः पराध्योऽष्टमो यत् उद्गीतः कतमा कतमा ऋक् कतमत् कतमत् साम कतमः कतमः उद्गीतः इति विमृष्टं भवति। वाक् एव ऋक् प्राणः साम। ओम इति एतत् अक्षरम् उद्गीतः तद्वा एतत् मिथुनं यत् वाक् च प्राणश्च ऋक् च साम च तत् एतत् मिथुनम्। ओम इति एतस्मिन् अक्षरे सगं सृज्यते यदा वै मिथुनौ समागच्छतः आपयतो वै तौ अन्योन्यस्य कामम् आपयिता ह वै कामानां भवति। यः एतत् एवं विद्वान् अक्षरम् उद्गीतम् उपास्ते तत्वै एतत् अनुज्ञाक्षरम् यत् हि किञ्च अनुजानाति। ओम इति एव तत् आह येषा उ एव समृद्धिः यत् अनुज्ञा समर्थयिता ह वै कामानां भवति। यः एतत् एवं विद्वान् अक्षरम् उद्गीतम् उपास्ते तेन इयं त्रयी विद्या वर्तते। ओम इति आश्रावयति। ओम इति शगंसति। ओम इति उद्गायति। एतस्य एव अक्षरस्य अपचित्यै महिम्ना रसेन तेन उभौ कुरुतः यः च एतत् एवं वेद यश्च न वेद नानातु विद्या च अविद्या च
यद् एव विद्यया करोति श्रद्धया उपनिषद तत् एव वीर्यवत्तरं भवति इति खलु एतस्य एव अक्षरस्य उपव्याख्यानं भवति इति प्रथमाध्यायस्य प्रथमः खण्डः। अथ प्रथमाध्यायस्य द्वितीयः खण्डः। प्राणशब्दवाच्य ब्रह्म उपासना। देवासुराः वै यत्र संयेतिरे उभये प्राजापत्याः तद्ध देवाः उद्गीतम् आजह्रुः अनेन एनान् अभिभविष्याम इति तेह नासिक्यं प्राणम् उद्गीतम् उपासाञ्चक्रिरे तगंह असुराः पाप्मना विविदुः तस्मात् तेन उभयं जिघ्रति सुरभि च दुर्गन्धि च पाप्मना हि एषः विद्धः। अथः वाचम् उद्गीतम् उपासाञ्चक्रिरे तागंह असुराः पाप्मना विविदुः तस्मात् तया उभयं वदति सत्यं च अनृतं च पाप्मना हि एषा विद्धा। अथः चक्षुः उद्गीतम् उपासाञ्चक्रिरे ततः असुराः पाप्मना विविदुः तस्मात् तेन उभयं पश्यति दर्शनीयं च अदर्शनीयं च पाप्मना हि एतत् विद्धम्। अथः श्रोत्रम् उद्गीतम् उपासाञ्चक्रिरे ततः असुराः पाप्मना विविदुः तस्मात् तेन उभयगं शृणोति श्रवणीयं च अश्रवणीयं च पाप्मना हि एतत् विद्धम्। अथ ह मनः उद्गीतम् उपासाञ्चक्रिरे ततः असुराः पाप्मना विविदुः तस्मात् तेन उभयगं संकल्पयते संकल्पनीयं च असंकल्पनीयं च पाप्मना हि एतत् विद्धम्। अतः या एवायं मुख्यः प्राणः तम् उद्गीतम् उपासाञ्चक्रिरे तं ह असुराः ऋत्वा विदध्वंसुः यथा अश्मानम् आखणं ऋत्वा विध्वगंसेत एवम्। यथा अश्मानम् आखणं ऋत्वा विध्वगंसत एवगं हयेव स विध्वगंसते य एवं विधि पापं कामयते यः च एनम् अभिदासति सः एषोऽश्मा आखणः न एव एतेन सुरभि न दुर्गन्धि विजानाति अपहत पाप्मा हि एषः तेन यदश्नाति यत्पिबति तेन इतरान् प्राणान् अवति एतम् एव अन्ततः अवित्वा उत्क्रामति व्याददाति एव अन्तत इति तगंह अंगिराः उद्गीतम् उपासाञ्चक्रे एतम् एव आङ्गिरसं मन्यन्ते अङ्गानां यत्र सः तेन तगंह बृहस्पतिः उद्गीतम् उपासाञ्चक्रे एतम् एव बृहस्पतिं मन्यन्ते वाक् हि बृहति तस्य एष पतिः तेन तगंह आयास्य उद्गीतम् उपासाञ्चक्रे एतम् एव आयास्यं मन्यन्ते आस्यात् यत् अयते तेन तगंह बको दाल्व्यो विदाञ्चकार सः नैमिषीयाणाम् उद्गाता बभूव सः स्म एभ्यः कामान् आगायति आगाताः वै कामानां भवति यः एतत् एवं विद्वान् अक्षरम् उद्गीतम् उपास्ते इति अध्यात्मम् इति प्रथमाध्यायस्य द्वितीयः खण्डः। अथ प्रथमाध्यायस्य तृतीयः खण्डः अधिदैवतप्रकरणम्। अथ अधिदैवतम् यः एव असौ तपति
तम् उद्गीथम् उपासीत उद्यन्वा एष प्रजाभ्यः उद्गायति उद्यगं स्तमो भयम् अपहन्ति अपहन्ताः वै भयस्य तमसो भवति य एवं वेद समानः उ एव अयं च असौ च उष्णः अयम् उष्णः असौ स्वरः इतीमम् आचक्षते स्वरः इति प्रत्यास्वरः इति अमुम् तस्मात् वा एतम् इमम् अमुं च उद्गीतम् उपासीत अथ खलु व्यानम् एव उद्गीतम् उपासीत यद्वै प्राणिति स प्राणो यत् अपानिति सो अपानः अथ यः प्राणापानयोः सन्धिः सः व्यानो यो व्यानः सा वाक् तस्मात् अप्राणन् अनपानन् वाचम् अभिव्याहरति या वाक् सा ऋक् तस्मात् अप्राणन् अनपानन् ऋचम् अभिव्याहरति या ऋक् तत्साम तस्मात् अप्राणन् अनपानन् सामगायति यत्साम सः उद्गीतः तस्मात् अप्राणन् अनपानन् उद्गायति अतो यानि अन्यानि वीर्यवन्ति कर्माणि यथा अग्नेः मन्थनम् आजेः शरणं दृढस्य धनुषः आयमनम् अप्राणन् अपानगं स्थानि करोति एतस्य हेतोः व्यानम् एव उद्गीतम् उपासीत अथ खलु उद्गीत अक्षराणि उपासीत उद्गीत इति प्राणः एव उत् प्राणेन हि उत्तिष्ठति वाक् गीः वाचोह गिरः इति आचक्षते अन्नं थम् अन्नेः इदगं सर्वगं स्थितं द्यौः एव उत् अंतरिक्षं गीः पृथिवी थम् आदित्यः एव उत् वायुः गीः अग्निः थम् सामवेदः एव उत् यजुर्वेदो गीः ऋग्वेदः थम् दुग्धे अस्मै वाक् दोहम् यो वाचो दोहः अन्नवान् अन्नादो भवति यः एतानि एवं विद्वान् उद्गीत अक्षराणि उपास्ते उद्गीतः इति अथ खलु आशीः समृद्धिः उपसरणानि इति उपासीत येन साम्नास्तोष्यन् स्यात् तत्साम उपधावेत् यस्यां रुचितां ऋचं यत् आर्षेयं तं ऋषिं यां देवताम् अभिष्टोष्यन् स्यात् तां देवताम् उपधावेत् येन छन्दसा स्तोष्यन् स्यात् तच्छन्दः उपधावेत् येन स्तोमेन स्तोष्यमाणः स्यात् तगं स्तोमम् उपधावेत् यां दिशम् अभिस्तोष्यन् स्यात् तां दिशम् उपधावेत् आत्मानम् अन्ततः उपसृत्यस्तु वीत कामं ध्यायन् अप्रमत्तो अभ्यासो हा यद् अस्मै स कामः समृध्येत यत् कामः स्तुवीत इति यत् कामः स्तुवीत इति प्रथमाध्यायस्य तृतीयः खण्डः अथ प्रथमाध्यायस्य चतुर्थः खण्डः स्वरशब्दवाच्य ब्रह्म उपासना ओम इति एतत् अक्षरम् उद्गीतम् उपासीत ओम इति हि उद्गायते तस्य उपव्याख्यानं देवा वै
मृत्योर्बिभ्यतः त्रयीं विद्यां प्राविशन् ते छन्दोभिः आच्छादयन् यत् आच्छादयन् तच्छन्दसां छन्दस्त्वं तान् उतत्र मृत्युः यथा मत्स्यम् उदके परिपश्येत् एवं पर्यपश्यत् रुचिसां नियजुषि तेनु विदित्वा ऊर्ध्वा रुचः साम्नो यजुषः स्वरम् एव प्राविशन् यदा वा रुचम् आप्नोति ॐ इति एव अतिस्वरति एवगं साम एवं यजुः एषवु स्वरो यदेतत् अक्षरम् एतत् अमृतम् अभयम् तत्प्रविश्य देवाः अमृताः अभयाः अभवन् सह य एतत् एवं विद्वान् अक्षरं प्रणौति एतत् एव अक्षरगं स्वरम् अमृतम् अभयं प्रविशति तत्प्रविश्य यत् अमृताः देवाः तत् अमृतो भवति इति प्रथमाध्यायस्य चतुर्थः खण्डः। अथ प्रथमाध्यायस्य पञ्चमः खण्डः। भूमशब्दवाच्य ब्रह्म उपासना। अथ खलु यः उद्गीतः सः प्रणवो यः प्रणवः सः उद्गीतः इति असौ वा आदित्यः उद्गीतः एष प्रणवः। ॐ इति हि एष स्वरन् एति एतं वु एव अहम् अभ्यगासिषं तस्मात् मम त्वम् एकः असि इति हा कौशीतकिः पुत्रम् उवाच रश्मीन् त्वं पर्यावर्तयात् बहवो वै ते भविष्यन्ति इति अधिदैवतम्। अथ अध्यात्मं यः एव अयं मुख्यः प्राणः तम् उद्गीतम् उपासीत। ॐ इति हि एष स्वरन् एति एतं वु एव अहम् अभ्यगासिषं तस्मात् मम त्वम् एकः असि इति हा कौशीतकिः पुत्रम् उवाच प्राणगंस्त्वं भूमानम् अभिगायतात् बहवो वै मे भविष्यन्ति इति। अथ खलु यः उद्गीतः सः प्रणवो यः प्रणवः सः उद्गीतः इति होतृषदनात् हा एवापि दुरुद्गीतम् अनुसमाहरति इति प्रथमाध्यायस्य पञ्चमः खण्डः। अथ प्रथमाध्यायस्य षष्ठः खण्डः। इयं ये वर्क् अग्निः साम तत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते। इयं एव सा अग्निः अमः तत् साम अन्तरिक्षम् एवर्क् वायुः साम तत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते। अन्तरिक्षम् एव सा वायुः अमः तत्साम द्यौः एवर्क् आदित्यः साम तत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते। द्यौः एव सा आदित्यः अमः तत्साम नक्षत्राणि एवर्क् चन्द्रमाः साम तत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते।
नक्षत्राणि एव सा चन्द्रमाः अमः तत्सामा अथ यत् एतत् आदित्यस्य शुक्लम्भाः सा एव ऋक् अथ यन्नीलं परः कृष्णं तत्सामा तत् एतत् एतस्यां रुचि अध्यूढगं सामा तस्मात् रुचि अध्यूढगं सामगीयते अथ यत् एव एतत् आदित्यस्य शुक्लम्भाः सा एव सा अथ यत् नीलं परः कृष्णं तत् अमः तत्सामा अथ यः एषः अन्तरादित्ये हिरण्मयः पुरुषो दृश्यते हिरण्यश्मश्रुः हिरण्यकेशः आप्रणखात् सर्वः एव सुवर्णः तस्य यथा कप्यासं पुण्डरीकम् एवम् अक्षिणी तस्य उदिति नाम सः एष सर्वेभ्यः पाप्मभ्यो उदितः उदेति ह वै सर्वेभ्यः पाप्मभ्यो य एवं वेद तस्य ऋक् च साम च गेष्णो तस्मात् उद्गीतः तस्मात् तु एव उद्गाता एतस्य हि गाता स एष ये च अमुष्मात् पराञ्चो लोका तेषां च ईष्टे देवकामानां च इति अधिदैवतम् इति प्रथमाध्यायस्य षष्ठः खण्डः अथ प्रथमाध्यायस्य सप्तमः खण्डः अथ अध्यात्मं वाक् एव ऋक् प्राणः साम तत् एतत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते वाक् एव सा प्राणो अमः तत् साम चक्षुः एव ऋक् आत्मा साम तत् एतत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते चक्षुः एव सा आत्मा अमः तत् साम श्रोत्रम् एव ऋक् मनः साम तत् एतत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते श्रोत्रम् एव सा मनो अमः तत् साम अथ यत् एतद् अक्ष्णः शुक्लम्भाः सा एव ऋक् अथ यत् नीलं परः कृष्णं तत् साम तत् एतत् एतस्यां रुचि अध्यूढगं साम तस्मात् रुचि अध्यूढगं साम गीयते अथ यत् एव एतत् न अक्ष्णः शुक्लम्भाः सा एव सा अथ यत् नीलं परः कृष्णं तत् अमः तत् साम अथ यः एषः अन्तः अक्षिणि पुरुषो दृश्यते सा एव ऋक् तत्साम तदुक्तं तद्यजुः तद्ब्रह्म तस्य एतस्य तत् एव रूपं यत् अमुष्य रूपं यौ अमुष्य गेष्णौ तौ गेष्णौ यन्नाम तन्नाम स एष ये च एतस्मात् अर्वाञ्चो लोकाः तेषां च ईष्टे मनुष्यकामानां च इति तद्य इमे वीणायां गायन्ति एतं ते गायन्ति तस्मात् ते धनसनयः अथ यः एतत् एवं विद्वान् साम गायति उभौ स गायति सः अमुना एव सः एष ये च अमुष्मात् पराञ्चो लोकाः तान् च आप्नोति देवकामागंश्च अथ अनेन एव ये च एतस्मात् अर्वाञ्चो लोकाः तागंश्चाप्नोति मनुष्यकामाञ्च तस्मात् ऊह एवं विदुद्गाता ब्रूयात्
कं ते कामम् आगायानि इति एषः हि एव कामागानस्य ईष्टे य एतत् एवं विद्वान् सामगायति इति प्रथमाध्यायस्य सप्तमः खण्डः। अथ प्रथमाध्यायस्य अष्टमः खण्डः। आकाशशब्दवाच्य ब्रह्म उपासना। त्रयः ह उद्गीथे कुशला बभूवुः। शिलकः शालावत्यः चैकितायिनो दाल्व्यः प्रवाहणो जैवलिः इति ते ह ऊचुः। उद्गीथे वै कुशलाः स्म हन्त उद्गीथे कथां वदामः इति तथा इतिहासमुपविशुः। साः प्रवाहणो जैवलिः उवाच भगवन्तौ अग्रे वदताम् ब्राह्मणयोः वदतोः वाचकं श्रोष्यामि इति। साः शिलकः शालावत्यः चैकितायनं दाल्भ्यम् उवाच हन्तत्वा पृच्छामि इति। पृच्छ इति होवाच सा का साम्नो गतिरिति। स्वरः इति होवाच स्वरस्य का गतिरिति। प्राणः इति होवाच प्राणस्य का गतिरिति। अन्नमिति होवाच अन्नस्य का गतिरिति। आपः इति होवाच अपां का गतिरिति। असौ लोकः इति होवाच अमुष्यलोकस्य का गतिः इति। न स्वर्गं लोकम् अतिनयेत् इति होवाच स्वर्गं वयं लोकगं साम अभिसंस्थापयामः स्वर्गसगं स्थावगं हि साम इति। तगं ह शिलकः शालावत्यः चैकितायनं दाल्भ्यम् उवाच अप्रतिष्ठितं वै किल ते दाल्भ्य साम यस्त्वेततर्हि ब्रूयात् मूर्धा ते विपतिष्यति इति। मूर्धा ते विपतेत् इति। हन्ताहम् एतद्भगवतो वेदानि इति। विद्धीति होवाच अमुष्य लोकस्य का गतिरिति। अयं लोकः इति होवाच अस्य लोकस्य का गतिरिति। न प्रतिष्ठां लोकम् अतिनयेत् इति होवाच प्रतिष्ठां वयं लोकगं सामभिः सगं स्थापयामः प्रतिष्ठा सगं स्थावगं हि साम इति। सगं ह प्रवाहणो जैवलिरिवाच अन्तवद्वै किल ते शालावत्य साम यस्त्वेतर्हि ब्रूयात् मूर्धा ते विपतिष्यति इति। मूर्धा ते विपतेत् इति। अन्त अहम् एतद्भगवतो वेदानि इति। विद्धीति होवाच इति प्रथमाध्यायस्य अष्टमः खण्डः। अथ प्रथमाध्यायस्य नवमः खण्डः। आकाशशब्दवाच्य ब्रह्म उपासना। अस्य लोकस्य का गतिरिति। आकाशः इति होवाच सर्वाणि हवा इमानि भूतानि आकाशात् एव समुत्पद्यन्ते आकाशं प्रत्यसंयन्ति। आकाशो हि एवेभ्यो ज्यायान्। आकाशः परायणं सह एष परोवरीयान् उद्गीतः सह एषो अनन्तः परोवरीयो हास्य भवति परोवरीयसोह लोकान् जयति। यः एतत् एवं विद्वान् परोवरीयागं सम् उद्गीतम् उपास्ते तगं हयेतम् अतिधन्वा शौनक उदरशाण्डिल्याय उक्त्वा उवाच यावत्त एनं प्रजायाम् उद्गीतं वेदिष्यन्ते परोवरीयाः येभ्यस्तावत् अस्मिन् लोके
जीवनं भविष्यति तथा अमुष्मिन् लोके लोकः इति सः यः एतत् एवं विद्वान् उपास्ते परो वरीयः एव अस्यास्मिन् लोके जीवनं भवति तथा अमुष्मिन् लोके लोकः इति लोके लोकः इति प्रथमाध्यायस्य नवमः खण्डः। अथ प्रथमाध्यायस्य दशमः खण्डः। आपद्धर्म उषस्तिकाण्डः। बटचीहतेषु कुरुषु अटिक्या सह जायया उषस्तिः चाक्रायण इभ्यग्रामे प्रद्राणक उवास सह हेभ्यं उल्माषान् खादन्तं बिभिक्षे तगुंहोवाच नेतोऽन्ये विद्यन्ते यच्च ये मे इमे उपनिहिता इति एतेषां मे देहि इति होवाच तान् अस्मै प्रददौ हन्त अनुपानम् इति उच्छिष्टं वै मे पीतकं स्यात् इति होवाच न स्वित् एते अपि उच्छिष्टा इति न वै अजीविष्यम् इमा न खादन् इति होवाच कामोम उदपानम् इति कामोम उदकपानम् इति सह खादित्वा अतिशेषान् जायाय आजहार साग्र एव सुभिक्षा बभूव तान् प्रतिगृह्य निदधौ साह प्रातः सञ्जिहान उवाच यद्बतान्नस्य लभेमहि धनमात्रां राजासौ यक्ष्यते स मा सर्वैरातिज्यै वृणीत इति तं जाया उवाच अन्त पत इम एव कुल्माषा इति तान् खादित्वा अमुं यज्ञं विततमेयाय तत्र उद्गातॄन् आस्तावे स्तोष्यमाणान् उपोपविवेश सः प्रस्तोतारम् उवाच प्रस्तोतर्या देवता प्रस्तावम् अन्वायत्त तां चेत् अविद्वान् प्रस्तोष्यसि मूर्धा ते विपतिष्यति इति एवम् एव उद्गातारम् उवाच उद्गातः या देवता उद्गीतम् अन्वायत्त तां चेत् अविद्वान् उद्गास्यसि मूर्धा ते विपतिष्यति इति एवम् एव प्रतिहर्तारम् उवाच प्रतिहर्तर्या देवता प्रतिहारम् अन्वायत्त तां चेत् अविद्वान् प्रतिहरिष्यसि मूर्धा ते विपतिष्यति इति तेह समारता तूष्णीम् आसाञ्चक्रिरे इति प्रथमाध्यायस्य दशमः खण्डः। अथ प्रथमाध्यायस्य एकादशः खण्डः। अथ हयेनं यजमानः उवाच भगवन्तं वा अहं विविदिषाणि इति उषस्तिः अस्मि चाक्रायणः इति होवाच स होवाच भगवन्तं वा अहं येभिः सर्वैः आर्त्विज्यैः पर्येषिषं भगवतो वा अहम् अवित्या अन्यान् अवृषि भगवान् तु एव मे सर्वैः आर्त्विज्यैः इति तथा इति अथ तर्हि एते एव समतिसृष्टाः स्तुवतां यावत् तेभ्यो धनं दद्याः तावन्मम दद्या इति तथा इति हा यजमानः उवाच अथ हयेनं प्रस्तोता उपससाद प्रस्तोतर्या देवता प्रस्तावम् अन्वायत्त तां चेत् अविद्वान् प्रस्तोष्यसि मूर्धा ते विपतिष्यति इति
मा भगवान् अवोचत् कथम सा देवता इति प्राणः इति होवाच सर्वाणि हवा इमानि भूतानि प्राणम् एव अभिसंविशन्ति प्राणम् अभिवुज्जिहते सा एषा देवता प्रस्तावम् अन्वायत्ता तां चेत् अविद्वान् प्रस्तोष्यः मूर्धा ते व्यपतिष्यते तथा उक्तस्य मया इति अतः एनम् उद्गाता उपससाद उद्गातः या देवता उद्गीतम् अन्वायत्ता तां चेत् अविद्वान् उद्गास्यसि मूर्धा ते विपतिष्यति इति मा भगवान् अवोचत् कथमा सा देवता इति आदित्यः इति होवाच सर्वाणि हवा इमानि भूतानि आदित्यम् उच्चैस्तन्तम् गायन्ति सैषा देवता उद्गीतम् अन्वायत्ता तां चेत् अविद्वान् उद्गास्यः मूर्धा ते व्यपतिष्यत् तथोक्तस्य मया इति अथाह एनं प्रतिहर्ता उपससाद प्रतिहर्तः या देवता प्रतिहारम् अन्वायत्ता तां चेत् अविद्वान् प्रतिहरिष्यसि मूर्धा ते विपतिष्यति इति मा भगवान् अवोचत् कथमा सा देवता इति अन्नम् इति होवाच सर्वाणि हवा इमानि भूतानि अन्नम् एव प्रतिहरमाणानि जीवन्ति सैषा देवता प्रतिहारम् अन्वायत्ता तां चेत् अविद्वान् प्रतिहरिष्यः मूर्धा ते व्यपतिष्यति तथा उक्तस्य मया इति तथा उक्तस्य मया इति प्रथमाध्यायस्य 11 खण्डः अथ प्रथमाध्यायस्य 12 खण्डः अथ क्षौवः उद्गीतः तत्र बकोदाल्ब्यो ग्लावो वा मैत्रेयः स्वाध्यायम् उद्वव्राज तस्मै श्वेतः प्रादुर्बभूव तम् अन्ये श्वानः उपसम्मेत्य ऊचुः अन्नं नो भगवान् आगायतु अशनायामव इति तान् होवाच इह एव मा प्रातरुपसमीयत इति तद्ह भको दाल्व्यो ग्लावो वा मैत्रेयः प्रतिपालयांचकार तेह यथा एव इदं बहिष्पवमानेन स्तोष्यमाणाः संरब्धाः सर्पन्ति इति एवम् आसश्रुपुः तेह समुपविश्य हिंचक्रुः ओ अदा मो पिबा मो देवो वरुणः प्रजापतिः सविता अन्नमिह हरत् अन्नपते अन्नमिहाहरा हरो इति प्रथमाध्यायस्य 12 खण्डः अथ प्रथमाध्यायस्य 13 खण्डः स्तोमनिर्णयम् अयं वावलोको हा उकारो वायुः इकारः चन्द्रमाः अथकारः आत्मा इहकारः अग्निः ईकारः आदित्यः ऊकारः
निहव एकारः विश्वे देवाः औः ईकारः प्रजापतिः हिंकारः प्राणः स्वरो अन्नं या वाक् विराट् अनिरुक्तस्त्रयोदशः स्तोभः संचारो हुंकारः दुग्धे अस्मै वाक् दोहं यो वाचो दोहः अन्नवान् अन्नादः भवति य एताम् एवगं साम्नाम् उपनिषदं वेद इति प्रथम अध्यायस्य त्रयोदशः खण्डः इति प्रथमोऽध्यायः।